गौरीशं भज गौरीशं गौरीशं भज मन्दमते जलभवदुस्तरजलधिसुतरणं ध्येयं चित्ते शिवहरचरणम् अन्योपायं नहि सत्यं गेयं शङ्कर शङ्कर नित्यम् दारापत्यं क्षेत्रं वित्तं देहं गेहं सर्वमनित्यम् इति परिभावय सर्वमसारं गर्भविकृत्या स्वप्नविचारम् मलवैचित्र्ये पुनरावृत्तिः पुररपि जननी जठरोत्पत्तिः पुनराप्यासाकुलितं जठटं किं न हि मुचंसि कथये चित्तम् मायाकल्पितमैन्द्रं जालं न हि तत्सत्यं दृष्टिविकारं ज्ञाते तत्त्वे सर्वमसारं मा कुरु विषयविचारम्। మా ఇంటికి క్షీరాబ్ది పుత్రి మహాలక్ష్మి రావో మా ఇంటికి, లక్ష్మీ రావో మా ఇంటికి, కాళ్ళకు గల్గల్ గజ్జలతోను చేతికి గలగల గాజులతోను ముక్కకు ముచ్చపు ముక్కెరతోను మెళ్ళో హారాలతో కదిలి రావమ్మా లక్ష్మీ రావో మా ఇంటికి, క్షీరాబ్ది పుత్రి వరలక్ష్మీ రావో మా ఇంటికి. अध्वरकोटि गङ्गागमनं कुरुते योगं चेन्द्रियदमनं ज्ञानविहीनः सर्वमतेन न भवति मुक्तो जन्मसितेन। सोऽहं हंसो ब्रह्मोवाहं शुद्धानन्दस्तत्त्वपरोऽहम् अद्वैतोऽहं सङ्गविहीने चेन्द्रियवात्मनि निखिले लीने। शङ्कर किङ्कर मा कुरु चिन्तां चिन्तामणिना विरचितमेतत् यः सद्भक्त्या पठति नित्यं ब्राह्मणि लीनो भवति सत्यम् इति श्रीचिन्तामणि विरचितं गौरीशाष्टकं सम्पूर्णम्। विबुधाधिपते जिनेशकान्ते वदनाभाजितयामिनीशकान्ते नवकुन्दविराजमानदन्ते नलिनाभं प्रणमाम्यहं पदन्ते। विकचाम्बुरुहां विलासचोरैरतिशीतैः प्रवहद्दयाम्बुपूरैः शशिशेखरचिन्तनुत्तरङ्गैस्तरसालोकय देवी मामपाङ्गैः। अवनीधरनायकस्य कन्ये कृपणं मां परिपालयाति धन्ये विधिमाधव वासवादिमान्ये द्रुतमुन्मूलितभक्तलोकदैन्ये। कुचनिन्दितशातकुम्भशैले मणिकाञ्चीवलयोल्लसद्दुकूले परिपालय मां भवानि बाले त्रिजगद्रक्षणजागरूकलीले।